शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटेतुकूलचौराय तस्मै कृष्णाय संसारमहीरहस्य बीजाय मणिकृतविधुर्परैकृतवासुकी भवो भवतु भव्याय लीलाताण्डवपण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलाम्बुधौ विधुयो श्रीगौरवास्याम्बुजात् ज्ञातवाशेषं मतेर्वतसा सिद्धान्तमुक्तावली गूढार्थां स्तनुते यथा मतिमहादेव स्वरेषां बुधे। इदानीं पक्षता मूले पक्षता निरूपणे संगते रप्रदर्शनात् तां प्रदर्शयति पक्षवृत्तित्वमित्यत्रेति। व्याप्तिस्साध्य किं परामर्शः नाम किं व्याप्यस्य पक्षवृत्तित्वधीः परामर्श उच्यते इति उक्तम्। किन्तु कारिकावल्यां तत्र किमर्थं व्याप्तिनिरूपणानन्तरं पक्षतायाः निरूपणम् इत्यादिकं तत्र न उक्तमस्ति। अतः तस्य पूरणम् अत्र क्रियते। पक्षवृत्तित्वम् इत्यत्र पक्षवृत्तित्वं नाम किम् इति संगत्य किम् इति एककार्यकारित्वरूपसंगत्य तथा च प्रकृतस्य परामर्शस्य घटकतया पक्षधर्मत्वमपि प्रकृतम्। परामर्शे अंशद्वयमस्ति, व्याप्तिः पक्षधर्मता इति। व्याप्तिनिरूपणं जातं यत् तद् घटकीभूतः अपरः अंशः पक्षवृत्तित्वम्। तदुपपादकत्व रूप उपोद्घात संगत्या पक्षता निरूपणम्। तर्हि तत्र कीदृशसंगति इति चेत् उपोद्घात संगति। तत्र अग्रे उच्यते व्याप्तिनिरूपित एककार्यकारित्वम् एव संगतिरिति बोध्यम्। व्याप्तिनिरूपित एककार्यकारित्वम् कीदृशम् एकं कार्यं तत्र अनुमित्यात्मकम् एकं कार्यं तत्प्रति यथा परामर्शस्य ज्ञानम् अपेक्षते तद् घटकीभूतांशानामपि ज्ञानम् अपेक्षते। अतः तद् घटकत्वेन अस्ति, प्रयोजकत्वेन अस्ति पक्षधर्मता ज्ञानं, पक्षता ज्ञानम्। अतः प्रकृते तस्यापि निरूपणं क्रियते इति आगतमस्ति। मूले पक्षतालक्षणस्य स्पष्टतयानुक्तेः पक्षतालक्षणं स्वातन्त्र्येण प्रदर्शयन् मूलार्थमाह सुषाधैषेति। सुषाधैषा शून्या सिद्धिर्यत्र न तिष्ठति स पक्षः इत्युक्तम्। किन्तु तत्र सिषाधैषा विरह शून्य सिषाधैषया शून्या सिद्धिर्यत्र न तिष्ठति इति उक्तम्। वस्तुगत्या तस्य यथावत् स्वरूपं न लभ्यते इत्यतः सिषाधैषा प्रविष्टसिद्धिभावः पक्षता इति उक्तम्। घनगर्जितेन मेघानुमितस्थले अव्याप्त्यापत्या सिषाधैषा मात्रस्य पक्षतात्वं निषेधति। सिषाधैषा मात्रं न पक्षता विनापि सिषाधैषां घनगर्जितेन मेघानुमानः। तत्र किम् इच्छायाः अनुमित्सायाः अपेक्षा नास्ति। मेघानुमानात् मेघानुमितेः अत एव वक्ष्यमाणदूषणादेव अत एव साध्यसन्देहोऽपि न पक्षता। किं सन्देह वक्ष्यमाणदूषणं नाम किं सिद्धौ सत्यामपि सिषाधैषा सत्त्वे अनुमितिर्भवत्येव इति। साध्यसन्देहस्य अभावेपि सिद्धिसत्त्वेपि अनुमित्सायां सत्याम् अनुमितिर्भवति इत्यतः एव साध्यसन्देहोऽपि न पक्षता इति प्राचीनमतस्य खण्डनम्। सिषाधैषा विरहरूप विशेषणस्य प्रयोजनमाह सिद्धौ सत्याम् इति। सिद्धौ सत्यां कुत्र अस्ति? सिद्धौ सत्यामपि सिषाधैषा सत्त्वे अनुमितिर्भवत्येव अतः सिषाधैषा विरह विशिष्टत्वं सिद्धौ विशेषणम् जातम्। अतः नाम तत्र अनुमितिनिर्वाहकपक्षता सिद्ध्यर्थं कुत्र सिद्धौ सत्त्वे सिषाधैषायां सत्याम् अनुमितिनिर्वाहार्थं पक्षता अपेक्षते। तत्सिद्ध्यर्थं च सिद्धौ सिषाधैषा विरहवैशिष्ट्यं विशेषणं दीयते। तत्र सिषाधैषायां सत्याम् असत्यामपि तत्र सिषाधैषायां सत्याम् असत्यामपि पक्षता। तत्र सिषाधै किं यत्र वा तथा च सिद्धिर्न कुत्र विशेषणं तथा च यत्र सिद्धिर्नास्ति तत्र सिषाधैषायां सत्यामसत्यामपि पक्षता। किमर्थं? विशेष्याभावप्रयुक्त विशिष्टाभावः। यत्र सिद्धिर्नास्ति तत्र सिषाधैषा भवतु मा भवतु तत्र सिद्धिरूपविशेषणाभावप्रयुक्तः विशिष्टाभावरूपपक्षता सिद्ध्यति इति। तत्र सिषाधैषायां सत्यामसत्यामपि इति सत्याम् उभयाभावप्रयुक्तस्य नाम
सत्यां नाम सिषाधैषायां सत्याम् उभयाभावः। किमर्थम् उभयाभावः? विशेषणं किं? सिषाधैषा विरहः विशेषणं, सिद्धिः विशेष्यं। यदि सिद्धिर्नास्ति सिषाधैषा च अस्ति तर्हि सिषाधैषा विरहरूप विशेषणं सिद्धिरूप विशेष्यम् उभयमपि नास्ति इति कृत्वा उभयाभाव प्रयुक्त विशिष्टाभावः। असत्याम् असत्यां नाम सिषाधैषायाम् असत्यां सिषाधैषा विरहरूप विशेषणस्य सत्त्वेपि सिद्धिरूप विशेष्यस्य अभावात् विशेष्याभाव प्रयुक्त विशिष्टाभावः। असत्यां विशेष्याभाव प्रयुक्तस्य उक्त विशिष्टाभावस्य सत्त्वादिति भावः। पुस्तकस्य एतादृशपङ्क्तेः अन्वयः किञ्चित् क्लिष्टकरः भवति यदि अस्माभिः जागरूकतया न भाव्यते। किमुच्यते अत्र? किम् असत्यां सत्याम् इत्यादिकं भाति। सिद्धौ सत्याम् असत्यामपि इति। तत्र सिद्धौ सत्याम् असत्यामपि विवक्षता। नाम सिद्धिरस्ति नास्ति। कथं? यत्र सिद्धिरस्ति सिषाधैषा च नास्ति तत्र न पक्षता। सिषाधैषा विरह विशिष्ट सिद्धेः सत्त्वात्। सिद्धौ सत्याम् असत्यामपि। सत्यां नाम सिद्धौ सत्यां विशेषणाभाव मात्र प्रयुक्तस्य विशिष्टाभावस्य। नाम सिद्धिर किं सिद्धिरस्ति सिषाधैषा च अस्ति। सिद्धिरस्ति सिषाधैषा च अस्ति तर्हि तत्र किं भवति? सिषाधैषा रूप विशेषणाभाव अभाव प्रयुक्तः विशिष्टाभावः सिद्ध्यति। सिषाधैषा अस्ति अस्ति सिद्धिश्च अस्ति यतः सिषाधैषा विरह विशिष्ट सिद्धिर्नास्ति इति कृत्वा तत्र विशेषणाभाव प्रयुक्त विशिष्टाभावः। असत्यां तु उभयाभाव प्रयुक्तस्य विशिष्टाभावस्य सत्त्वात्। असत्यां नाम यदि सिद्धिर्नास्ति सिषाधैषा च अस्ति तर्हि किम् अस्ति? पुनः विशेषण विशेष्य उभयाभाव प्रयुक्तः विशिष्टाभावः। सिद्धेः सत्त्वादिति। सिद्धेः सत्त्वेन नाम सिद्धेः नाम सिषाधैषा विरह विशिष्ट सिद्धेः सत्त्वेन तदभाव रूप पक्षतायाः अभावात् तत्र नानुमितिः। सिषाधैषा विरह वैशिष्ट्यं च सिद्धौ एककालावच्छेदेन एकात्मवृत्तित्वम्। इदानीं किमस्ति? सिषाधैषा विरह विशिष्टा सिद्धिः तत्र स्वरूप समवायोभयघटित सामानाधिकरण्यं सम्बन्धः तदपि एककालावच्छिन्नत्वं सामानाधिकरण्ये निवेशनीयम्। किमर्थम् इति चेत् तेन सिषाधैषा कालीन सिद्धेः कालिक संबंधेन सिषाधैषा विरह विशिष्ट सत्त्वसत्त्वेपि नक्षति। नाम यदा सिद्धिरस्ति सिषाधैषा च अस्ति तदा कालान्तरेण सिषाधैषा विरह वैशिष्ट्यं सिद्धौ आनेतुं शक्यते वा न वा? स्वरूप समवायोभयघटित सामानाधिकरण्यं किन्तु भिन्नकालावच्छिन्नं यत् सामानाधिकरण्यं तादृश सामानाधिकरण्य संबंधेन चेत् सिषाधैषा विरह वैशिष्ट्यं सिद्धौ यदा सिषाधैषा अस्ति तदानीमप्यस्ति इति कृत्वा तत्र सिषाधैषा विरह विशिष्ट रूप सिद्धेरेव सत्त्वात् अनुमितिर्न स्यात्। परामर्श रूप कारण सत्त्वे सिद्धरूप विरोधि सत्त्वे यद्यनुमित्सा स्यात् तदा तस्याः उत्तेजकत्वं वाच्यं न च एतत् संभवति। उत्तेजकत्वं नाम किं? कारण सकल कारण समवधाने सति प्रतिबंधक सत्त्वे यत् सत्त्वे कार्योत्पत्तिः तस्य उत्तेजकत्वम्। तर्हि अनुमितिं प्रति कारण समवधानं नाम परामर्शः, प्रतिबंधकं च सिद्धिः। एतदवस्थायां यदि सिषाधैषा भवति चेत् तस्य उत्तेजकत्वं खलु वक्तव्यं। तर्हि इदं वस्तुगत्या नैव सिद्ध्यति पृथक्तया स्वीक्रियते चेत्। तदेव अग्रे उच्यते खलु किमिति? यत्र परामर्शानन्तरं सिद्धिः, परामर्शः सिद्धिः ततः सिषाधैषा। तत्र सिषाधैषा काले परामर्शरूप कारणाभाव नाशात् तत्र कारणाभावादेव अनुमितिर्न भवति। एवमेव यत्र सिद्धि परामर्श सिषाधैषाः क्रमेण भवन्ति तत्र सिषाधैषा काले सिद्धिरूप प्रतिबंधकाभावादेव तत्र अनुमितिर्भवति। परामर्शः तदनु सिद्धिः सिद्धेनन्तरं सिषाधैषा तर्हि सिषाधैषा काले परामर्शो नष्टः। तर्हि कारणाभावादित्र एव तत्र कार्यं नोत्पद्यते। सिद्धिरूप कार्य प्रतिबंधकत्वादिति वक्तव्यस्य अपेक्षा नास्ति। सिषाधैषा रूप उत्तेजकत्वमस्ति इत्यतः तत्र कार्यम् उत्पद्यते इत्यपि उत्पादयितुं नैव शक्यते। द्वितीयस्तरे कथमस्ति? सिद्धिपरामर्श सिषाधैषाः तत्र सिद्धिरूप प्रतिबंधकं सिषाधैषा काले नष्टं, क्षणे नष्टं। तर्हि तत्र प्रतिबंधकाभावादेव तत्र अनुमितिरुत्पद्यते। तर्हि सिषाधैषायाः किं प्रयोजनं? सिषाधैषा तदा एव उत्तेजकं स्यात् यदि उत्तेजका स्यात् यदि सिद्धिकाले तत् स्यात् चेत् अनुमितिर्भवति इति। सिद्धिकाले तु सिद्धिस्तु नश्यति सिषाधैषा काले अस्मिन् प्रकल्पे।
एवं यत्र सिषादेशा सिद्धिपरामर्शाः तत्र सिद्धिरूप किं सिषादैषयैव नास्ति उत्तेजकत्वम् उपपादयितुम् उत्तेजकत्वेन अभिप्रेतं तिष्ठेत् खलु तदेव नास्ति तर्हि एवं रूपेण यत्र क्वापि पश्यतु कारण प्रतिबंधक उत्तेजकत्वेन अभिप्रेतानां पदार्थानाम् एकस्मिन् क्षणे समवधानमेव न सम्भवति योग्यविभुविशेषगुणानां स्वोत्तरवृत्तिविशेषगुणराश्यत्वनियमात् किमर्थं परामर्शः सिद्धिः सिषादेशः एका तु इच्छा अन्यद्वयं तु ज्ञानम् इति कृत्वा तेषाम् एकस्मिन् क्षणे समवधानमेव न सम्भवति इति कृत्वा समवधानं सम्भवति चेदेव खलु तर्हि तस्य उत्तेजकत्वम् उपपादयितुं शक्यते इदं सर्वं चापेक्षितं स्यात् इदं सर्वं सिषादेशाविरहवैशिष्ट्यादिकम् उत्तेजकत्वे सत्येव खलु उत्तेजकविरहविशिष्टस्यैव प्रतिबन्धकत्वम् इत्यादिकं वक्तव्यम् उत्तेजकत्वमेव तस्य नोपपादयितुं शक्यते चेत् किं तद्विरहवैशिष्ट्यं निवेश्य तस्य प्रतिबन्धकत्वं तदभावस्य कारणं तर्हि तत्र न च एतत् सम्भवति ननु यत्रेति परामर्शानन्तरं परामर्शद्वितीयक्षणे ततः सिद्ध्युत्पत्तिद्वितीयक्षणे ततः सिषादेश नाम सिद्धेः उत्पत्तिद्वितीयक्षणे सिषा नाम तृतीयक्षणे क्रमेण अन्यत्र क्रमेण नाम अव्यवधानेन एवं अन्यत्रापि यत्र नाम अन्यदपि परमुटेशन्स् उच्यते किं परामर्श सिषादेशा सिद्धयः क्रमेण भवन्ति एवं सिद्धि सिषादेशा परामर्शाः एवं सिषादेशा परामर्श सिद्धयश्च सर्वत्रापि त्रितयम् एकस्मिन् क्षणे तु न अवस्थातुं शक्यते सिद्धिकाले परामर्शकाले च सिद्धिकाले परामर्शकाले च न सिषादेशः एवं अन्यत्रापि सिद्धिकाले परामर्शकाले च न सिषादेशः योग्यविशेषगुणानां योगपद्य निषेधात् तत् कथं सिषादेशः विरहविशिष्टत्वं सिद्धेर्विशेषणमिति चेन्न यत्र समूहालम्बनात्मक सिद्ध्यात्मकः परामर्शः सिषादे किं वह्निव्याप्य धूमवान् पर्वतो वह्निमान् इति सिद्ध्यात्मकः परामर्शः तदुत्तरं सिषादेशात् तत्र सम्भवति तर्हि सिद्धिपरामर्शयोः एकत्रीकरणं कृतम् एकमेव ज्ञानं तत्समूहालम्बना वह्निमानिति प्रत्यक्षं स्मरणं वा ततः सिषादेशः तत्र पक्षता सम्पत्तये तद्विशेषणस्य आवश्यकत्वात् वह्निव्याप्य धूमवान् पर्वतो वह्निमान् अनुमिति इष्टसाधनता विषयकमिति शेषः अत्रापि प्रत्यक्षम् इति यतिरोच्यते नाम वह्निव्याप्य धूमवान् पर्वतो वह्निमान् इति प्रत्यक्षं तत्रापि अनुमिति इष्टसाधनता विषयकत्वमपि तत्र निवेशनीयम् किमर्थम् अनन्तरं सिषादेशः इत्युक्तं खलु अनुमित्सा इति इच्छां प्रति इष्टसाधनता ज्ञानं कारणं यदि इष्टसाधनता ज्ञानं पृथक्तयैव भवति न भवति चेत् इच्छासामग्र्याः प्राबल्यात् अनुमित्सैव जायते न तु सिद्धिविसिद्ध्यात्मकः परामर्शः अतः अनुमिति इष्टसाधनता विषयकमपि इदं ज्ञानं स्वीकर्तव्यं समूहालम्बना अनुमिति इष्टसाधनत्व विषयकमिति शेषः अन्यथा प्रत्यक्षोत्पत्तेः पूर्वम् अनुमिति इष्टसाधनता धीस्वीकारे इच्छासामग्र्याः प्रतिबन्धात् प्रत्यक्षमेव न स्यात् नाम सिद्ध्यात्मकपरामर्शात् प्राक्षणे अनुमिति इष्टसाधनता ज्ञानं नाम प्रथमक्षणे अनुमिति इष्टसाधनता ज्ञानं द्वितीयक्षणे वह्निव्याप्य धूमवान् पर्वतो वह्निमान् इत्याकारक प्रत्यक्षात्मक सिद्ध्यात्मकः परामर्शः तृतीयक्षणे अनुमित्सा इति यदि वक्तुं शक्यते खलु इति चेत् यदि प्रत्यक्षात् प्राक्षणे नाम सिद्ध्यात्मकपरामर्शात् प्राक्षणे यदि अनुमिति इष्टसाधनता ज्ञानं निवेश्यते तर्हि इच्छासामग्र्याः प्राबल्यात् प्रत्यक्षमेव न जायेत अनुमित्सैव जायेत अतः तत्र अनुमिति इष्टसाधनता विषयकत्वमपि प्रत्यक्षे निवेशनीयमेव भवतु इदानीम् अद्य अत्रैव स्थापयामः अग्रे इदं तु बोध्यम् इति अग्रे गच्छति